यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन तेहनाकं महिमानः सत्यन्तं यत्र पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसयसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मयं कामेश्वरो वैश्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराजमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुष अन्तःपरार्धात् पृथिव्ये समुद्रपर्यन्ताय एकराळीति तदप्येष श्लोको विगितो मरुतः परिवेष्टारो मरुतस्य वसनगृहे आवीक्षितस्य कामप्रेर्विश्वे देवाः सभासद इति।